अधः श्रीदक्षिणामूर्तिद्वादशनामस्तोत्रं प्रथमं दक्षिणामूर्ति दक्षिणामूर्तिद्वितीयं मुनिसेवितः ब्रह्मरूपी तृतीयं च चतुर्थं तु गुरुत्तमः पञ्चमं वटमूलस्थः षष्ठं वेदप्रियस्तदा सप्तमं तु महायोगी अष्टमं त्रिजगद्गुरुः नवमं च विशुद्धात्मा दशमं कामितार्धदः एकादशं महातेजा द्वादशं मोक्षदायकः द्वादशैतानि नामानि सर्वलोकगुरोः कलौ यः पठेन् नित्यमाप्नोति नरो विद्यामनुत्तमाम् अधः श्रीदक्षिणामूर्तिद्वादशनामस्तोत्रं प्रथमं दक्षिणामूर्तिद्वितीयं मुनिसेवितः ब्रह्मरूपी तृतीयं च चतुर्धन्तु गुरुत्तमः पञ्चमं वटमूलस्तः षष्ठं वेदप्रियस्तथा सप्तमं तु महायोगी अष्टमं त्रिजगद्गुरुः नवमं च विशुद्धात्मा दशमं कामितार्दः एकादशं महातेजा द्वादशं मोक्षदायकः द्वादशैतानि नामानि सर्वलोकगुरोः कलौ यः पठेन् नित्यमाप्नोति नरो विद्यामनुत्तमाम् अधः श्रीदक्षिणामूर्तिद्वादशनामस्तोत्रं प्रथमं दक्षिणामूर्तिद्वितीयं मुनिसेवितः ब्रह्मरूपी तृतीयं च चतुर्थं तु गुरुत्तमः पञ्चमं वटमूलस्थः षष्ठं वेदप्रियस्तदा सप्तमं तु महायोगी अष्टमं त्रिजगद्गुरुः नवमं च विशुद्धात्मा दशमं कामितार्दधः एकादशं महातेजा द्वादशं मोक्षदायकः द्वादशैतानि नामानि सर्वलोकगुरोः कलौ यः पठेन् नित्यमाप्नोति नरो विद्यामनुत्तमाम्